लोकसभा निर्वाचनस्य प्रथमचरणार्थं नामाङ्कन प्रक्रिया प्रवर्तमाना। भाजपा इत्येतस्य दलस्य वरिष्ठनेता केन्द्रीय मन्त्री च डॉ जितेन्द्र सिंहः अद्य उधमपुरासनात् नामाङ्कनं कुर्यात्। झारखण्डतः राज्यसभासनद्वये अद्य भवेत् निर्वाचनम्। अद्य प्रातः 9 वादनात् सायं 4 वादनपर्यन्तं विधानसभा परिसरे तत्र भवेत् मतदानं। सायमेव भवेत् मतगणना अपि। उच्चतमन्यायालयस्य निर्देशानुसारम् अद्य SBI इति निर्वाचनबन्धस्य विशिष्टं परिचयपत्रं क्रमाङ्कं च संविभाजयेत्। अद्य न्यायालयेन सर्वाः सूचनाः सर्वजनसमक्षं प्रस्तोतुं निर्देशः दत्तः आसीत्। दिल्ल्याः मुख्यमन्त्री अरविन्द केजरीवालः अद्य ईडी इत्येतस्य समक्षं नवीम् अधिसूचनां प्राप्य उपस्थितः भवेत्। मद्यनीति भ्रष्टाचार प्रकरणे तद्विरुद्धं भवेत् परिपृच्छा। प्रबोवो सुबियांतो इंडोनेशिया देशस्य राष्ट्रपतिः निर्वाचितः जातः। गिब्रान राकाबुमिंग राका इत्यसौ अग्रिमः उपराष्ट्रपतिः इति घोषितः। अक्टोबर मासस्य 20 दिनाङ्के कार्यभारस्वीकृतिः। स्विस ओपन बैडमिंटन इत्याख्यायाः प्रतियोगितायाः द्वितीयक्रमे भारतस्य PV सिन्धुः जापानस्य तोमोका मियाजाकी इत्यस्याः सम्मुखं भवेत्। पुरुषस्य एकलवर्गे किदाम्बी श्रीकान्तः मलेशिया देशस्य शीर्षस्तरीयं ली ज़िजिया इत्येतं विरुध्य क्रीडेत्। अभिवादये, अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ताप्रसारणे। अथ वार्ताः विस्तरेण। ऐषमः लोकसभा निर्वाचनस्य प्रथमचरणाय नामाङ्कनाधिसूचना प्रवर्तितं गतास्ति। एतस्मिन् चरणे 21 राज्यानां 2,100 आसनेषु अप्रैल मासस्य 19 दिनाङ्के मतदानानि आयोजयिष्यन्ते। एतेषु आसनेषु प्रत्याशिनः तावत् मार्च मासस्य 27 दिनाङ्कं यावत् नामाङ्कनपत्रं पञ्जीकर्तुं शक्नुवन्ति। नामाङ्कनपत्राणाम् अन्वीक्षणं मार्च मासस्य 28 दिनाङ्के भविष्यति। तदनु प्रत्याशिनः नामप्रत्यावर्तनं मार्च मासान्तं यावत् कर्तुं शक्ष्यन्ति। तत्रैव बिहारराज्ये होलीपर्व आलक्ष्य नामाङ्कनपत्रं मार्च मासस्य 28 दिनाङ्कं प्रपूरयितुं शक्यते। अत्र क्रमे उधमपुर संसदीयासनार्थं भाजपेति दलप्रत्याशिः अथ केन्द्रीय मन्त्री डॉ जितेन्द्र सिंहः अद्य कठुआ उपायुक्त कार्यालये नामाङ्कनपत्रं प्रपूरयिष्यति। प्रथमे चरणे तावत् तमिलनाडु राज्यस्य 39 आसनेषु निर्वाचनं भविष्यति। सममेव राजस्थान, उत्तर प्रदेश, मध्य प्रदेश, असम, उत्तराखंड, महाराष्ट्र, बिहार, पश्चिम बंगाल, अरुणाचल प्रदेश, मणिपुर, मेघालय, मिजोरम, नागालैंड, अंडमान निकोबार, जम्मू कश्मीर, लक्षद्वीप, पुडुचेरी, सिक्किम, छत्तीसगढ़, त्रिपुरा राज्येषु निर्धारितासनेभ्यः मतदानानि अनुष्ठास्यन्ते। झारखण्डतः राज्यसभायाः 2 आसनाभ्याम् अद्य मतदानं भविष्यति। राज्यसभयोः सदस्ययोः भारतीय जनता पार्टी दलस्य समीर उरावः, कांग्रेस दलस्य धीरज प्रसादः साहू इत्येतयोः कार्यकालः मई मासस्य 3 दिनाङ्के पूर्णं भविष्यति। एतदर्थम् एते रिक्तासने पूरयितुं निर्वाचनस्य आवश्यकता अस्ति। मतदानम् अद्य प्रातः 9 वादनात् आरभ्य सायं 4 वादनं यावत् झारखण्ड विधानसभा परिसरे भविष्यति। मतगणना च अद्य सायमेव भविष्यति। झारखण्डे राज्यसभायाः आहत्य 6 आसनानि सन्ति। निर्वाचनायोगः समेषां राज्यानां मुख्य निर्वाचनाधिकारिणः पत्रं विलिख्य निर्दिष्टवन्तः यत् निर्वाचनाचार संहितायाः प्रवर्तनानन्तरम् आयोगद्वारा प्रवर्तितानां निर्देशानाम् अनुपालनं तत्कालप्रभावेण कुर्वन्तु। अत्रान्तरे विभिन्नस्थलेभ्यः अवैधाचारदुर्घटनानां सूचनाः समायान्ति। मार्च मासस्य 21 दिनाङ्कं यावत् प्रतिवेदनं प्रेषयन्तु। अत्रान्तरे अवैधधनसङ्ग्रहणस्य भूमिकाम् अवरोद्धुं स्वीयप्रतिबद्धतायाः अन्तर्गतं भारतीय निर्वाचनायोगेन अनेके पदक्रमाः उत्थापिताः सन्ति।
उच्चतमन्यायालयस्य निर्देशे स्टेट बैंक ऑफ इंडिया अद्य निर्वाचनबन्धस्य अद्वितीयं परिचयपत्रं क्रमाङ्कं च जनसमक्षम् आनेष्यति। गतवादश्रवणे न्यायालयेन SBI इत्येतस्मै अनुबन्धस्य विशिष्टक्रमाङ्कं समेत्य सर्वाः सूचनाः मार्च मासस्य 21 दिनाङ्कं यावत् दातुं निर्देशाः प्रदत्ताः आसन्। प्रधानमन्त्री नरेन्द्र मोदी नवदिल्ली स्थिते भारत मण्डपम् इत्यत्र आयोज्यमाने नवाचार महाकुम्भम् इत्यत्र ह्यः सम्बोधितवान्। कतिपयवर्षेभ्यः स्टार्टअप इति क्षेत्रजगति भारतेन अभूतपूर्व प्रगतिः प्रदर्शिता अस्ति। अवधेयं यत् भारतमण्डपम् इत्यत्र आयोज्यमाने एतस्मिन् विशालसङ्गमे समेषामपि राज्यानां 3,000-प्रतिनिधयः 3,000 भविष्योद्यमिनः अथ 50,000 व्यावसायिकागन्तुकाः अपि सहभागितां समाचरितवन्तः। प्रधानमन्त्री प्रत्येकस्मिन् क्षेत्रे उत्कृष्टकार्याय भारतीयनवाचारान् श्लाघितवान्। प्रधानमन्त्री उक्तवान् यत् 47-उत्तर-2000-तमाब्दस्य विकसितभारतस्य संरचनायां नवाचारस्य महती भूमिका अस्ति। प्रधानमन्त्री उक्तवान् यत् नवाचार प्रणाली न केवलं महानगराणि यावत् सीमिता अस्ति, अपितु भारतस्य नवाचारक्रान्तेः नेतृत्वं देशस्य लघुनगराणां युवानः अपि कुर्वन्तः सन्ति। देश ने स्टार्टअप इंडिया अभियान के तहत इनोवेटिव आइडियाज को एक प्लेटफॉर्म दिया, उनको फंडिंग के सोर्स से कनेक्ट किया, एजुकेशनल इंस्टीट्यूशंस में इंक्यूबेटर स्थापित करने का अभियान भी चलाया। हमारा स्टार्टअप इकोसिस्टम सिर्फ बड़े मेट्रो शहर तक सीमित नहीं है, ये देश के 600 से अधिक जिलों तक पहुंच चुका है। प्रधानमन्त्री उक्तवान् यत् भारतस्य युवशक्तेः सामर्थ्यम् अद्य सम्पूर्णमपि जगत् पश्यति। प्रधानमन्त्रिणा उक्तं यत् देशेन नवाचार पारिस्थितिक निर्माण दिशि अनेके पदक्षेपाः उत्थापिताः। एग्रीकल्चर, टेक्सटाइल, मेडिसिन, ट्रांसपोर्ट, स्पेस, इवन मैंने देखा योगा में स्टार्टअप शुरू हुए हैं, आयुर्वेद में स्टार्टअप शुरू हुआ है, 300, 400 की संख्या में है। स्पेस में 50 से अधिक सेक्टर्स में भारत के स्टार्टअप बहुत अच्छा काम कर रहे हैं और ऑलरेडी हमारे स्टार्टअप स्पेस शटल लॉन्च करने लगे हैं जी। इंडोनेशिया देशस्य निर्वाचनायोगेन आधिकारिकतया प्रबोवो सुबियांतो इत्येषः देशस्य अग्रिमः राष्ट्रपतिः घोषितः अस्ति। अवधेयं यत् इंडोनेशिया देशे राष्ट्रपतिपदाय ऐषमः फेब्रुवरी मासस्य समाचरिते निर्वाचने 72-वर्षीयः श्री सुबियांतो इत्येषः 58.59% मितानि मतानि प्राप्तवान्। स्वीयं प्रतिद्वन्द्विनम् अनीस् बास्वेडन् इत्येतं च पराजितवान्। सममेव इंडोनेशिया देशस्य निर्वाचनायोगेन निवर्तमानस्य राष्ट्रपतेः जोको विडोवो इत्येतस्य पुत्रः गिब्रान राकाबुमिंग राका इत्येषः अग्रिमः उपराष्ट्रपतिः घोषितः अस्ति। नवनिर्वाचितं राष्ट्रपति उपराष्ट्रपति द्वयमपि ऐषमः अक्टोबर मासस्य 20 दिनाङ्कतः कार्यभारं सम्भालयिष्यति। असम राज्यस्य कुमार भास्कर वर्म संस्कृत पुरातनाध्ययन विश्वविद्यालये द्वितीय दीक्षांत समारोहः यः भव्यतया अनुष्ठितं गतः। अत्र समारोहे असम प्रदेशस्य राज्यपालः कुमार भास्कर वर्म संस्कृत पुरातनाध्ययन विश्वविद्यालयस्य कुलाधिपतिः गुलाबचंद कटारिया इत्यसौ गतसत्रीयान् उत्तीर्णान् छात्रान् शोधछात्रान् च उपाधिं प्रदत्तवान्। एतस्य कार्यक्रमस्य उद्घाटनं विश्वविद्यालयस्य ग्रन्थालय सभागारे जातम्। तत्र विशिष्टातिथित्वेन भारतीय भाषा समितेः अध्यक्षः पद्मश्रिया विभूषितः चमुकृष्णशास्त्री अभजत्। एतस्मिन् कार्यक्रमे विश्वविद्यालयस्य कुलपति कुलसचिवादयः सर्वे आचार्याः छात्राः च विशेषोत्साहेन अलङ्कृताः दरीदृष्टाः। अत्र तावत् स्वर्णपदकानि 18 छात्रान् लब्धवन्तः। विशिष्टाचार्योपाधिं च 11 छात्राः अवाप्तवन्तः। पुनरपि तावत् अधुनातनीः प्रमुखवार्ताः।
मोदी लोकतन्त्रस्य तृतीयं शिखरसम्मेलनं सम्बोधितवान्। अन्ताराष्ट्रियप्रणाली संस्थानादीनां समावेशात्मकं लोकतान्त्रिकं सहभागसमन्वितं निष्पक्षं च स्वरूपं निर्मातुम् अद्य आसीत् तदीयम् आह्वानम्। लोकसभा निर्वाचनस्य प्रथमचरणार्थं नामाङ्कनप्रक्रिया प्रवर्तमाना। भाजपा इत्येतस्य दलस्य वरिष्ठनेता केन्द्रीयमन्त्री च डॉ जितेन्द्र सिंहः अद्य उधमपुरासनात् नामाङ्कनं कुर्यात्। झारखण्डतः राज्यसभासनद्वये अद्य भवेत् निर्वाचनम्। अद्य प्रातः 9:00 सायं 4:00 यावत् विधानसभा परिसरे तत्र भवेत् मतदानं। सायमेव भवेत् मतगणनापि। उच्चतमन्यायालयस्य निर्देशानुसारम् अद्य SBI इति निर्वाचनबन्धस्य विशिष्टं परिचयपत्रं क्रमाङ्कं च संविभाजयेत्। अद्य न्यायालयेन सर्वाः सूचनाः सर्वजनसमक्षं प्रस्तोतुं निर्देशः दत्तः आसीत्। दिल्ल्याः मुख्यमन्त्री अरविन्द केजरीवालः अद्य ईडी इत्यस्य समक्षं नवीम् अधिसूचनां प्राप्य उपस्थितः भवेत्। मद्यनीति भ्रष्टाचार प्रकरणे तद्विरुद्धं भवेत् परिपृच्छा। प्रबोवो सुबियांतो इंडोनेशिया देशस्य राष्ट्रपतिः निर्वाचितः जातः। गिब्रान राकाबुमिंग राका इत्यसौ अग्रिमः उपराष्ट्रपतिः इति घोषितः। अक्टोबर मासस्य 20 दिनाङ्के कार्यभारस्वीकृतिः। स्विस ओपन बैडमिंटन इत्याख्यायाः प्रतियोगितायाः द्वितीयक्रमे भारतस्य PV सिन्धुः जापानस्य तोमोका मियाजाकी इत्यस्याः सम्मुखं भवेत्। पुरुषस्य एकलवर्गे किदाम्बी श्रीकान्तः मलेशिया देशस्य शीर्षस्तरीयं ली ज़िजिया इत्येतं विरुध्य क्रीडेत्। अधुना एतत् वार्ता संस्करणं सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।